श्रीशनिस्तोत्रम्। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वे नमः। नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयाकृते। नमः पुष्कलगात्राय स्थूलरोमणेऽथवे नमः। नमो दीर्घाय शुष्काय कालदृष्टनमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्निरीक्षाय वे नमः। नमो घोराय रौद्राय भीषणाय कपालिने। नमस्ते सर्वभक्षाय बलिमुखनमोऽस्तु ते। सूर्यपुत्र नमस्तेस्तु भास्करे भयदाय च। अधोदृष्टे नमस्तेस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिषाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधार्ताय अतृप्ताय च वे नमः। ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे। तुष्टो ददासि वे राज्यं रुष्टो हरसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धविद्याधरोरगा त्वया विलोकिताः सर्वे नाशं यान्ति समूलतः। प्रसाद कुरु मे सौरे वारदो भव भास्करे। एवं स्तुतस्तदा सौरिर्ग्रहराजो महाबलः। श्रीराहुस्तोत्रम्। राहुर्दानवमन्त्री च सिंहिकाचित्तनन्दनः। अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः। रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः। ग्रहराजसुधापाये राकातिथ्यभिलासुकः। कालदृष्टिकालरूपः श्रीकण्ठहृदयाश्रयः। विधुं तुदः सैहिकेयो घोररूपो महाबलः। ग्रहपीडाकरो दृष्टो रक्तनेत्रो महोदरः। पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः। यः पठेन् महती पीडा तस्य नश्यति केवलम्। आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुस्तथा। ददाति राहुस्तस्मै यः पठे स्तोत्रमुत्तमं। सततं पठेत् यस्तु जीवेद् वर्षशतं नरः। श्रीकेतुस्तोत्रम्। केतुः कालः कलयिता धूम्रकेतुविवर्णकः। लोककेतुर्महाकेतुः सर्वकेतुर्भयप्रदः। रौद्रो रुद्रप्रियो रुद्रः क्रूरकर्मा सुगन्धधृक्। पलाशपुष्पसङ्काशश्चित्रयज्ञोपवीतधृक्। तारागणविमर्दो च जैमिनेयो महाधिपः। पञ्चविंशतिनामानि केतुर्यः सततं पठेत् तस्य नश्यति बाधाश्च सर्वाः केतुप्रसादतः। धनधान्यपशूनां च भवेद्वद्विर्नसंशयः। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वे नमः। नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयाकृते। नमः पुष्कलगात्राय स्थूलरोमणेऽथवे नमः। नमो दीर्घाय शुष्काय कालदृष्टनमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्निरीक्षाय वे नमः। नमो घोराय रौद्राय भीषणाय कपालिने। नमस्ते सर्वभक्षाय बलिमुखनमोऽस्तु ते।
सूर्यपुत्र नमस्तेस्तु भास्करे भयदाय च अधोदृष्टे नमस्तेस्तु संवर्तक नमोऽस्तु ते नमो मन्दगते तुभ्यं निस्त्रिषाय नमोऽस्तु ते तपसा दग्धदेहाय नित्यं योगरताय च नमो नित्यं शुद्धार्ताय अतृप्ताय च वे नमः ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे तुष्टो ददासि वे राज्यं रुष्टो हरसि तत्क्षणात् देवासुरमनुष्याश्च सिद्धविद्याधरोरगा त्वया विलोकिताः सर्वे नाशं यान्ति समूलतः प्रसाद कुरु मे सौरे वारदो भव भास्करे एवं स्तुतस्तदा सौरिर्ग्रहराजो महाबलः श्रीराहुस्तोत्रम् राहुर्दानवमन्त्री च सिंहिकाचित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजसुधापायी राकातिथ्यभिलासुकः कालदृष्टिकालरूपः श्रीकण्ठहृदयाश्रयः विधुं तुदः सैहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दृष्टो रक्तनेत्रो महोदरः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः यः पठेन् महती पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुस्तथा ददाति राहुस्तस्मै यः पठे स्तोत्रमुत्तमं सततं पठेत् यस्तु जीवेद् वर्षशतं नरः श्रीकेतुस्तोत्रम् केतुः कालः कलयिता धूम्रकेतुविवर्णकः लोककेतुर्महाकेतुः सर्वकेतुर्भयप्रदः रौद्रो रुद्रप्रियो रुद्रः क्रूरकर्मा सुगन्धधृक् पलास्पपुष्पसङ्कासश्चित्रयज्ञोपवीतधृक् तारागणविमर्दो च जैमिनेयो महाधिपः पञ्चविंशतिनामानि केतुर्यः सततं पठेत् तस्य नश्यति बाधाश्च सर्वाः केतुप्रसादतः धनधान्यपशूनां च भवेद्वद्विर्नसंशयः नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वे नमः नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयाकृते नमः पुष्कलगात्राय स्थूलरोमणेऽथवे नमः नमो दीर्घाय शुष्काय कालदृष्टनमोऽस्तु ते नमस्ते कोटराक्षाय दुर्निरीक्षाय वे नमः नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय बलिमुखनमोऽस्तु ते सूर्यपुत्र नमस्तेस्तु भास्करे भयदाय च अधोदृष्टे नमस्तेस्तु संवर्तक नमोऽस्तु ते नमो मन्दगते तुभ्यं निस्त्रिषाय नमोऽस्तु ते तपसा दग्धदेहाय नित्यं योगरताय च नमो नित्यं शुद्धार्ताय अतृप्ताय च वे नमः ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे तुष्टो ददासि वे राज्यं रुष्टो हरसि तत्क्षणात् देवासुरमनुष्याश्च सिद्धविद्याधरोरगा त्वया विलोकिताः सर्वे नाशं यान्ति समूलतः प्रसाद कुरु मे सौरे वारदो भव भास्करे एवं स्तुतस्तदा सौरिर्ग्रहराजो
ग्रहराजो महाबलः। श्रीराहुस्तोत्रम्। राहुर्दानवमन्त्री च सिंहिकाचित्तनन्दनः। अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः। रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः। ग्रहराजसुधापाये राकातिथ्यभिलासुकः। कालदृष्टिकालरूपः श्रीकण्ठहृदयाश्रयः। विधुं तुदः सैहिकेयो घोररूपो महाबलः। ग्रहपीडाकरो दृष्टो रक्तनेत्रो महोदरः। 25 नामानि स्मृत्वा राहुं सदा नरः। यः पठेन् महती पीडा तस्य नश्यति केवलम्। आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुस्तथा। ददाति राहुस्तस्मै यः पठे स्तोत्रमुत्तमं। सततं पठेत् यस्तु जीवेद् वर्षशतं नरः। श्रीकेतुस्तोत्रम्। केतुः कालः कलयिता धूम्रकेतुविवर्णकः। लोककेतुर्महाकेतुः सर्वकेतुर्भयप्रदः। रौद्रो रुद्रप्रियो रुद्रः क्रूरकर्मा सुगन्धधृक्। पलास्पपुष्पसङ्कासश्चित्रयज्ञोपवीतधृक्। तारागणविमर्दो च जैमिनेयो महाधिपः। 25 नामानि केतुर्यः सततं पठेत् तस्य नश्यति बाधाश्च सर्वाः केतुप्रसादतः। धनधान्यपशूनां च भवेद्वद्विर्न संशयः। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च। नमः कालाग्निरूपाय कृतान्ताय च वे नमः। नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च। नमो विशालनेत्राय शुष्कोदरभयाकृते। नमः पुष्कलगात्राय स्थूलरोमणेऽथवे नमः। नमो दीर्घाय शुष्काय कालदृष्ट नमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्निरीक्षाय वे नमः। नमो घोराय रौद्राय भीषणाय कपालिने। नमस्ते सर्वभक्षाय बलिमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेस्तु भास्करे भयदाय च। अधोदृष्टे नमस्तेस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिषाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च। नमो नित्यं क्षुधार्ताय अतृप्ताय च वे नमः। ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे। तुष्टो ददासि वे राज्यं रुष्टो हरसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धविद्याधरोरगा। त्वया विलोकिताः सर्वे नाशं यान्ति समूलतः। प्रसाद कुरु मे सौरे वारदो भव भास्करे। एवं स्तुतस्तदा सौरिर्ग्रहराजो महाबलः। श्रीराहुस्तोत्रम्। राहुर्दानवमन्त्री च सिंहिकाचित्तनन्दनः। अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः। रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः। ग्रहराजसुधापाये राकातिथ्यभिलासुकः। कालदृष्टिकालरूपः श्रीकण्ठहृदयाश्रयः। विधुं तुदः सैहिकेयो घोररूपो महाबलः। ग्रहपीडाकरो दृष्टो रक्तनेत्रो महोदरः। 25 नामानि स्मृत्वा राहुं सदा नरः। यः पठेन् महती पीडा तस्य नश्यति केवलम्। आरोग्यं पुत्रमतुलां
श्रियं धान्यं पशुस्तथा ददाति राहुस्तस्मै यः पठेत् स्तोत्रमुत्तमं सततं पठेत् यस्तु जीवेद् वर्षशतं नरः। श्रीकेतुस्तोत्रम्। केतुः कालः कलयिता धूम्रकेतुविवर्णकः लोककेतुर्महाकेतुः सर्वकेतुर्भयप्रदः रौद्रो रुद्रप्रियो रुद्रः क्रूरकर्मा सुगन्धधृक् पलास्पपुष्पसङ्कासश्चित्रयज्ञोपवीतधृक् तारागणविमर्दो च जैमिनेयो महाधिपः पञ्चविंशतिनामानि केतुर्यः सततं पठेत् तस्य नश्यति बाधाश्च सर्वाः केतुप्रसादतः धनधान्यपशूनां च भवेद्वद्विर्न संशयः। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वे नमः। नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयाकृते नमः पुष्कलगात्राय स्थूलरोमणेथवे नमः। नमो दीर्घाय शुष्काय कालदृष्टनमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्निरीक्षाय वे नमः। नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय बलिमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेस्तु भास्करे भयदाय च अधोदृष्टे नमस्तेस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिषाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधार्ताय अतृप्ताय च वे नमः। ज्ञानचक्षुर्नमस्तेस्तु कश्यपात्मजसूनवे तुष्टो ददासि वे राज्यं रुष्टो हरसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धविद्याधरोरगा त्वया विलोकिताः सर्वे नाशं यान्ति समूलतः। प्रसाद कुरु मे सौरे वारदो भव भास्करे एवं स्तुतस्तदा सौरिर्ग्रहराजो महाबलः। श्रीराहुस्तोत्रम्। राहुर्दानवमन्त्री च सिंहिकाचित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजसुधापाये राकातिथ्यभिलासुकः कालदृष्टिकालरूपः श्रीकण्ठहृदयाश्रयः विधुं तुदः सैहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दृष्टो रक्तनेत्रो महोदरः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः यः पठेन् महती पीडा तस्य नश्यति केवलम् आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुस्तथा ददाति राहुस्तस्मै यः पठेत् स्तोत्रमुत्तमं सततं पठेत् यस्तु जीवेद् वर्षशतं नरः। श्रीकेतुस्तोत्रम्। केतुः कालः कलयिता धूम्रकेतुविवर्णकः लोककेतुर्महाकेतुः सर्वकेतुर्भयप्रदः रौद्रो रुद्रप्रियो रुद्रः क्रूरकर्मा सुगन्धधृक् पलास्पपुष्पसङ्कासश्चित्रयज्ञोपवीतधृक् तारागणविमर्दो च जैमिनेयो महाधिपः पञ्चविंशतिनामानि केतुर्यः सततं पठेत् तस्य नश्यति बाधाश्च सर्वाः केतुप्रसादतः धनधान्यपशूनां च भवेद्वद्विर्न संशयः।